अथ 270तमः सर्गः। अपश्यंस्तु ततस्तत्र पितरम् पितुरालये जगाम भरतो द्रष्टुम् मातरम् मातुरालये। अनुप्राप्तम् तु तम् दृष्ट्वा कैकेयी प्रोषितम् सुतम् उत्पपात तदा हृष्टा त्यक्त्वा सौवर्णमासनम्। स प्रविश्यैव धर्मात्मा स्वगृहम् श्रीविवर्जितम् भरतः प्रेक्ष्य जग्राह जनन्याश्चरणौ शुभौ तम् मूर्ध्नि समुपाघ्राय परिष्वज्य यशस्विनम्। अङ्के भरतमारोप्य प्रष्टुम् समुपचक्रमे अद्य ते कतिचिद्रात्र्यश्च्युतस्यार्यकवेश्मनः अपि नाध्वश्रमः शीघ्रम् रथेनापततस्तव आर्यकस्ते सुकुशली युधा जिन्मातुलस्तव प्रवासाच्च सुखम् पुत्र सर्वम् मे वक्तुमर्हसि। एवम् पृष्टस्तु कैकेय्या प्रियम् पार्थिवनन्दनः आचष्ट भरतः सर्वम् मात्रे राजीवलोचनः। अद्य मे सप्तमी रात्रिश्च्युतस्यार्यकवेश्मनः अम्बायाः कुशली तातो युधा जिन्मातुलश्च मे। यन्मे धनम् च रत्नम् च ददौ राजा परन्तपः परिश्रान्तम् पथ्यभवत्ततोऽहम् पूर्वमागतः। राजवाक्यहरैर्दूतैस्त्वर्यमाणोऽहमागतः यदहम् प्रष्टुमिच्छामि तदम्बा वक्तुमर्हति। शून्योऽयम् शयनीयस्ते पर्यङ्को हेमभूषितः न चायमिक्ष्वाकुजनः प्रहृष्टः प्रतिभाति मे। राजा भवति भूयिष्ठमिहाम्बाया निवेशने तमहम् नाद्य पश्यामि द्रष्टुमिच्छन्निहागतः। पितुर्ग्रहीष्ये पादौ च तम् ममाख्याहि पृच्छतः। आहोस्विदम्बाज्येष्ठायाः कौसल्याया निवेशने तम् प्रत्युवाच कैकेयी प्रियवद्घोरमप्रियम् अजानन्तम् प्रजानन्ती राज्यलोभेन मोहिता। या गतिः सर्वभूतानाम् ताम् गतिम् ते पिता गतः। राजा महात्मा तेजस्वी यायजूकः सताम् गतिः। तच्छ्रुत्वा भरतो वाक्यम् धर्माभिजनवाञ्छुचिः पपात सहसा भूमौ पितृशोकबलार्दितः। हा हतोऽस्मीति कृपणाम् दीनाम् वाचमुदीरयन् निपपात महाबाहुर्बाहू विक्षिप्य वीर्यवान्। ततः शोकेन संवीतः पितुर्मरणदुःखितः विललाप महातेजा भ्रान्ताकुलितचेतनः। एतत्सुरुचिरम् भाति पितुर्मे शयनम् पुरा शशिनेवामलम् रात्रौ गगनम् तोयदात्यये। तदिदम् न विभात्यद्य विहीनम् तेन धीमता व्योमेव शशिना हीनमप्शुष्क इव सागरः। बाष्पमुत्सृज्य कण्ठेन स्वात्मना परिपीडितः प्रच्छाद्यवदनम् श्रीमद्वस्त्रेण जयताम्बरः। तमार्तम् देवसङ्काशम् समीक्ष्य पतितम् भुवि निकृत्तमिव सालस्य स्कन्धम् परशुना वने। माता मातङ्गसङ्काशम् चन्द्रार्कसदृशम् सुतम् उत्थापयित्वा शोकार्तम् वचनम् चेदमब्रवीत्। उत्तिष्ठोत्तिष्ठ किम् शेषे राजन्नत्र महायशः त्वद्विधा न हि शोचन्ति सन्तः सदसि सम्मताः। दानयज्ञाधिकारा हि शीलश्रुतितपोनुगा बुद्धिस्ते बुद्धिसम्पन्न प्रभेवार्कस्य मन्दिरे। सरुदित्वा चिरम् कालम् भूमौ परिविवृत्य च जननीम् प्रत्युवाचेदम् शोकैर्बहुभिरावृतः। अभिषेक्ष्यति रामम् तु राजा यज्ञम् नु यक्ष्यते इत्यहम् कृतसङ्कल्पो हृष्टो यात्रामयाशिषम्। तदिदम् ह्यन्यथाभूतम् यवदीर्णम् मनो मम पितरम् यो न पश्यामि नित्यम् प्रियहिते रतम्। अम्बकेनात्यगाद्राजा व्याधिना मय्यनागते धन्या रामादयः सर्वे यैः पिता संस्कृतः स्वयम्। न नूनम् माम् महाराजः प्राप्तम् जानाति कीर्तिमान् उपजिघ्रेत्तु माम् मूर्ध्नि तातः सम्नाम्य सत्वरम्।
क्व स पाणिः सुखस्पर्शस्तातस्याक्लिष्टकर्मणः यो हि माम् रजसा ध्वस्तमभीक्ष्णम् परिमार्जति यो मे भ्राता पिता बन्धुर्यस्य दासोऽस्मि सम्मतः तस्य माम् शीघ्रमाख्याहि रामस्याक्लिष्टकर्मणः पिता हि भवति ज्येष्ठो धर्ममार्यस्य जानतः तस्य पादौ ग्रहीष्यामि सहीदानीम् गतिर्मम धर्मविद्धर्मशीलश्च महाभागो दृढौ रतः आर्ये किमब्रवीद्राजा पिता मे सत्यविक्रमः पश्चिमम् साधु सन्देशमिच्छामि श्रोतुमात्मनः इति पृष्टा यथा तत्त्वम् कैकेयी वाक्यमब्रवीत् रामेति राजा विलपन् हासीते लक्ष्मणेति च स महात्मा परम् लोकम् गतो मतिमताम् वरः इतीमाम् पश्चिमाम् वाचम् व्याजहार पिता तव कालधर्मम् परिक्षिप्तः पाशैरिव महागजः सिद्धार्थास्तु नराराममागतम् सह सीतया लक्ष्मणम् च महाबाहुम् द्रक्ष्यन्ति पुनरागतम् तच्छ्रुत्वा विशसादैव द्वितीया प्रियशंसनात् विषण्णवदनो भूत्वा भूयः पप्रच्छ मातरम् क्व चेदानीम् स धर्मात्मा कौसल्यानन्दवर्धनः लक्ष्मणेन सह भ्रात्रा सीतया च समागतः तथा पृष्टा यथा न्यायमाख्यातुमुपचक्रमे मातास्य युगपद्वाक्यम् विप्रियम् प्रियशंसया स हि राजसुतः पुत्रचीरवासा महावनम् दण्डकान् सह वैदेह्या लक्ष्मणानुचरो गतः तच्छ्रुत्वा भरतस्त्रस्तो भ्रातुश्चारित्रशङ्कया स्वस्य वंशस्य माहात्म्यात् प्रष्टुम् समुपचक्रमे कच्चिन्न ब्राह्मणधनम् हृतम् रामेण कस्यचित् कच्चिन्नाढ्यो दरिद्रो वा तेनापापो विहिंसितः कच्चिन्न परदारान् वा राजपुत्रोऽभिमन्यते कस्मात् स दण्डकारण्ये भ्राता रामो विवासितः अथास्य चपला माता तत्स्वकर्म यथा तथम् तेनैव स्त्री स्वभावेन व्याहर्तुमुपचक्रमे एवमुक्ता तु कैकेयी भरतेन महात्मना उवाच वचनम् हृष्टा वृथा पण्डितमानिनी न ब्राह्मणधनम् किञ्चिद्धृतम् रामेण कस्यचित् कश्चिन्नाढ्यो दरिद्रो वा तेनापापो विहिंसितः न रामः परदारान् स चक्षुर्भ्यामपि पश्यति मया तु पुत्रः श्रुत्वैव रामस्येहाभिषेचनम् याचितस्ते पिता राज्यम् रामस्य च विवासनम् स स्ववृत्तिम् समास्थाय पिता ते तत्तथाकरोत् रामस्तु सह सौमित्रिः प्रेषितः सह सीतया तमपश्यन् प्रियम् पुत्रम् महीपालो महायशाः पुत्रशोकपरिद्यो नः पञ्चत्वमुपपेदिवान् त्वया त्विदानीम् धर्मज्ञ राजत्वमवलम्ब्यताम् त्वत्कृते हि मया सर्वमिदमेवम् विधम् कृतम् मा शोकम् मा च सन्तापम् धैर्यमाश्रय पुत्रका त्वदधीना हि नगरी राज्यम् चैतदनामयम् तत्पुत्र शीघ्रम् विधिना विधिज्ञैर्वसिष्ठमुख्यैः सहितो द्विजेन्द्रैः सङ्काल्य राजानमदीनसत्त्वमात्मानमुर्व्यामभिषेचयस्व इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 270तमः सर्गः।